ஸ்ரீமத் பாகவத மகாபுராணம் முதலாவது ஸ்கந்தம் 8வது அத்தியாயம். ஸ்ரீமத் பாகவத மகாபுராணம் ஃபர்ஸ்ட் ஸ்கந்தா 8th சாப்டர். பரீட்சித்தை காத்தலும் குந்தியின் துதியும். சூத உவாச்ச அத தே சம்பரேதானாம் ஸ்வானா उदगमिच्छतां धातुं सकृष्णा गङ्गायां पुरस्कृत्य ययुस्त्रियः ते निनियोदकं सर्वे विलप्य च भृशं पुनः आप्लुता हरिपादाब्ज रजपूतसरिज्जले तत्रासीनं कुरुपतिं धृतराष्ट्रं सहानुजं गान्धारीं पुत्रशोकार्तां भृतां कृष्णां च माधवः सान्त्वयामास मुनिभिर्हतबन्धूंषु सार्पितान् भूतेषु कालस्य गतिं दर्शयन्नः प्रतिक्रियां साधयित्वा जातशत्रो स्वं राज्यं कितवैर्हृतं घातयित्वा सतो राज्ञः कचस्पर्श क्षतायुषः याजयित्वाश्वमेधैस्थं त्रिभिरुत्तमकल्पकैः तद्यश पावनं दिक्षु शतमन्योरिवातनोत् आमन्त्र्य पाण्डुपुत्रांश्च शैनेयोद्धवसंयुतः द्वैपायनादिभिर्विप्रै पूजितै प्रतिपूजितः गन्तुं कृतमतिर्ब्रह्मन् द्वारकां रथमास्थितः उपलेभे भीतावन्तीम् उत्तरां भयविह्वलाम् उत्तरोवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यं त्वदभयं पश्ये यत्र मृत्युः परस्परम् अभिद्रवति मामीश सरस्तप्तायसो विभो कामं दहतु मां नाथ मामे गर्भो निपात्यतां सूत उवाच उपधार्य वचस्तस्य भगवान् भक्तवत्सलः अभाण्डवमिदं कर्तुं द्रौणेरस्त्रम् अभुद्यथ दर्ह्येवाथ मुनिश्रेष्ठ पाण्डवा पञ्चसायकान् आत्मनोऽभिमुखान् दीप्तान् आलक्ष्यास्त्राण्युपादधुः व्यसनं वीक्ष्य तत्तेषाम् अनन्यविषयात्मनां सुदर्शनेन स्वास्त्रेण स्वानां रक्षां व्यधाद्विभुः अन्तस्तः सर्वभूतानाम् आत्मा योगेश्वरो हरिः स्वमायया अवृणोद्गर्भं वैराट्याकुरुतन्तवे यद्यप्यस्त्रं ब्रह्मशिरस्त्वमोघं चाप्रतिक्रियं वैष्णवं तेज आसाद्य समसाम्यद्भृगुद्वः मामं स्थाह्येतदाश्चर्यं सर्वाश्चर्यं मयेच्युते य इदं मायया देव्या सृजत्यवतिहन्त्यजः ब्रह्म तेजो विनिर्मुक्तैरात्मजै सह कृष्णया प्रयाणाभिमुखं कृष्णम् इदमाह पृता सती कुन्त्युवाच नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितं मायाजवनिकाश्चन्नम् आज्ञादोक्षजम् अव्ययं न लक्ष्यसे मूढदृशा नटो नाट्यध्रो यथा तथा परमहंसानां मुनीनाम् अमलात्मनां भक्ति
भक्तियोगविधानार्थं कथं पश्येम हि स्त्रियः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये। यथा हृषीकेशखलेन देवकी कंसेन रुद्धातिशिरं शुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विबध्गणान्। विशान्महाग्ने पुरुषाधदर्शनात् असत्सभाया वनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतो द्रौण्यस्त्रतश्चास्म हरेभिरक्षिताः विबतः सन्धुनः शश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यत् स्यात् अपुनर्भवदर्शनं जन्मैश्वर्यश्रुतश्रीभिर्येधमानमदः पुमान् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम्। नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मारामाय शान्ताय कैवल्यपतये नमः। मन्ये त्वां कालमीशानाम् अनाधिनिधनं विभुं समं चरन्तं सर्वत्र भूतानां यन्मितः कलिः न वेद कश्चित् भगवंश्चिकीर्षितं तवेह मानस्य नृणां विडम्बनं न यस्य कच्चिद्धयितोऽस्ति कर्हिचिद् द्वेक्ष्यस्य यस्मिन् विषमामतिर्नृणां जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः तिर्यं ऋषिषु याधसु तदध्यन्त विडम्बनं गोप्याधदे त्वयि कृतागसि धाम तावद् याते दशाश्रुकलिलाञ्छन सम्भ्रमाक्षं वक्त्रं निनीय भयभावनया स्थितस्य सा मां विमोहयति भीरपि यद्बिभेति। केचिदाहुरजं जातं पुण्यश्लोकस्य कीर्तये यथो प्रियस्यान्ववाये मलस्येव चन्दनम् अपरे वसुदेवस्य देवक्यां याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय वदाय च सुरद्विषां भारावतारणायान्ये भुवो नाव इवो दधौ सीधन्त्या भूरि भारेण जातो ह्यात्मभुवार्थितः भवेस्मिन् क्लिश्यमानानाम् अविद्याकामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन शृण्वन्ति गायन्ति कृणन्त्यभीक्ष्णसः स्मरन्ति नन्दन्ति तवेहितं जनाः तयेव पश्यन्त्य चिरेण तावकं भवत्प्रवाहो परमं पदाम्बुजम् अभ्यद्यनस्त्वं स्वगृते देहितः प्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः येषां न चान्यत् भवतः पदाम्बुजात् परायणं राजसु योजितां हसां केवयं नाम रूपाभ्यां यदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि
ऋषिकाणामिवेशितुः नेयं शोभिक्ष्यते तत्र यथेद्धानीं गदाधर त्वयिपदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदा स्वृद्धाः सुपक्वौषधिवीरुदः वनाद्रिनद्युधन्वन्तो ह्येधन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्धि दृढं पाण्डुषु वृष्णिषु त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् रतिमुद्वहता दग्धा गङ्गेवौघमुधन्वती श्रीकृष्ण कृष्ण सकवृष्णृष भावनीदृक् राजन्यवंशद हनान पवर्गवीर्य गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिल गुरो भगवन्नमस्ते। सूत उवाच पृतयेतं कलपदै परिणुधाखिलोदयः मन्दं जहास वैकुण्ठो मोहयन्निव मायया तां भाडमित्युपामन्त्र्य प्रविश्य गजसाह्वयम् स्त्रियश्च स्वपुरं यास्यन् प्रेम्णा राज्ञा निवारितः व्यासाद्यैरीश्वरेहाज्ञै कृष्णेनाद्भुतकर्मणा प्रबोधितो भीतिहासैर्नाबुध्यत सुचार्पितः आह राजा धर्मसुतश्चिन्तयत् सुहृदां वदम् प्राकृतेनात्मना विप्र स्नेहमोहवशं गतः अहो मे पश्यताज्ञानं हृदि रूढं दुरात्मनः पारक्यस्यैव देहस्य बह्व्यो मे अक्षौहिणीर्हताः बालद्विजसुहृन्मित्र पितृभ्रातृगुरुरुहः न मे स्यान्निरयान्मोक्षो ह्यपि वर्षायुतायुतैः नैनो राज्ञप्रजा भर्धुर्धर्मयुद्धे वदोद्विषाम् इति मे न तु बोधाय कल्पते शासनं वचः स्त्रीणामद्धबन्धूनां द्रोहो योऽसाविहोत्थितः कर्मभृगृहमेधीयैर्नाहं कल्पो व्यपोहितुं यथा पङ्केन पङ्काम्बः सुरया वा सुराकृतं भूतहत्यां तथैवैकां न यज्ञैर्मार्ष्टुमर्हति. ஸ்ரீமத்பாகவத மகாபுராணம் முதலாவது ஸ்கந்தத்தில் 8வது அத்தியாயம் முற்றிற்று. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்த நாராயண அகில குரு பகவன் நமஸ்தே.